ध्वनिः कलचरणं कुर्मः। ॐ विश्वदेव सवितुर्दुरितानि परासु वा यद्भद्रं तन्न आसु वा वाक्यका क्षन्तव्यम्। यस्य ज्ञानदया सिन्धोरगाधस्यानघाउणाः सेव्यतामक्षयो धीराः स श्रिये चामृताय च। क्षण आम्। नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः। अस्माभिः गते पाठे यत् पठितं तद् एकवारं स्मरामः। वयं तत्र अमरकोशः इत्याख्यस्य ग्रन्थस्य प्रथमकाण्डस्य प्रथमं स्वर्गवर्गं पठन्तः स्मः अस्माकं क्रमे। तत्र अष्टचत्वारिंशः पाठः गतपाठः प्रवृत्तः अभूत्। तत्र वयं देवगङ्गायाः नामानि पठितवन्तः। तत्र आम्, मन्दाकिनी वियद्गङ्गा स्वर्णदीर्घिका मेरुः सुमेरुर्हेमाद्रि रत्नसानुस्सुरालयः इति श्लोकेन देवगङ्गायाः नामानि पठितानि। अद्य तावत् देवतरूणां पञ्चनामानि अस्माभिः पठिष्यन्ते। क्षणमेकम् अहं फलकं दर्शयामि। मन्ये फलकं भवद्भिः दृश्यमानं स्यात्। आ, एकक्षणम्। पञ्चैते देवतरवो मन्दारः पारिजातकः। हम्म। सन्तानः कल्पवृक्षश्च पुंसि वा हरिचन्दनम्। एतत् पद्यमद्य अस्माभिः विचारणीयमस्ति। किमुक्तं तत्र पञ्चानां देववृक्षाणाम् एकैकं नाम पञ्चदेवतरवः सन्ति। तेषां पञ्चदेवतरूणाम् एकमेकं नाम अस्ति इति। आम्। तर्हि तत्र क्रमशः गच्छामः। पञ्च एते देवतरवः। देवानां तरुः देवतरुः अथवा बहवः तरवः। तत्र कृप्लवनसन्तरणे सन्तरणयोः इति धातोः औणादिके उप्रत्यये कृते तरुशब्दः सिद्धः भवति। वृक्षपर्यायेषु अग्रे पठिष्यते। आम्। मन्दारः इति प्रथमः वर्तते। तस्य कथं विग्रहः कृतः? मन्दयते मोदयति। मदि ओहो तत् किं जायते। कक्षम्। सन्तानः चन्दयति। कुत्र प्राप्तः पाठः? अग्रे गन्तव्यं प्रीतम्। धर्मराजः तिरुपति
न न एतत्तु नागतम् एकक्षणं मम तत्र पुटात् भ्रष्टः एतत्तु जातमासीत् खलु एतत् बहु पूर्वं जातमस्ति अग्निर्वैश्वानरो श्लोकसङ्ख्यां पश्यतु महोदय। 48 49 ओ श्लोक संख्या ऊनपञ्चाशी सप्तविंशत् सप्तविंशतिः। अत्र अत्र अस्ति मोदयति मन्दयते मोदयति मदि एषः धातुः स्तुत्यर्थकः मोदार्थकः मदार्थकः स्वप्नार्थकः कान्त्यर्थकः गत्यर्थकः च एतावन्तः अर्थाः सन्ति तर्हि अग्रे किम् उच्यते अङ्गिमदि मन्दिभ्यः आरन् इति अस्ति तर्हि अत्र मदधातुः अपि अस्ति मदि नाम इदित् धातुः यः अस्ति सः पृथक्तया अपि गृहीतः अस्ति मन्द इत्यपि धातुः कश्चन अस्ति ततः आरन् इति प्रत्ययः औणादिकः तस्य आर इति अवशिष्यते मन्द आर मन्दार मन्दयते मोदयति इत्यत्र णिच् प्रत्ययः यदि स्वीकृतः प्रेरणार्थको वा स्वार्थको वा स्वार्थः स्वार्थकः अस्ति वा इति द्रष्टव्यम् तर्हि तस्यापि लोपः भवति णेरणिति अतः मन्द इति अवशिष्यते मन्द आर मन्दार मदि इदित् अतः नुमागमः भवति इदितो नुम् धातोः मन्दार ततः विभक्तिकार्ये कृते मन्दारः इति सिद्धं भवति मन्दा आरा अर्थात् धारा अस्य सरलत्वात् इति एवमपि विग्रहः कृतः वर्तते तर्हि धारा का तद् द्रष्टव्यम् तत्र विद्यमाना कापि नदी तस्याः धारा वा अथवा धाराशब्देन किं विवक्षितम् तद् ऐतिह्यानुसारं ज्ञातव्यम् मन्दार इति शब्दः द्वितीयः शब्दः पारिजातकः तत्र किं कथयति पारिणः अब्धेः जातः हम्म? इति पारिजातकः तर्हि पारिणः जातः इति विग्रहः भवति पञ्चमी समासः अत्र द्रष्टव्यः पारिणः जातः नाम पारीयः अस्ति तस्मात् जातः पारी नाम समुद्रः पारम् अस्य अस्ति इति पारी पारी पारिणौ पारिणः समुद्रस्य तटः भवति खलु इतः आरब्धः समुद्रः चेत् तत्र समाप्तः तत्र पारः पारभागः तस्य अस्ति अवारभागः अपि यदि अस्ति तर्हि कश्चन पारभागः अपि अस्ति पारः यस्य सः पारी अत इनिठनु इत्यनेन इनिः अत्र द्रष्टव्यः पारिणः जातः एवं पारिणः इत्यत्र पञ्चमी इति अस्ति चेत् पञ्चमी इति योगविभागेन समासः वक्तुं शक्यते पारिजात इति शब्दः यदा सिद्धः पारिन् इत्यत्र समासे नकारस्य तु लोपः भवति पारिजात इति यदा सिद्धः तदा स्वार्थे कन् प्रत्ययः अत्र उच्यते ततः कनः क अवशिष्यते पारिजात क पारिजातक हम्म? एवं शब्दः एषः सिद्धः भवति पारिजातकः 5387 किमस्ति सूत्रमेतत् पश्यामः एकवारं 5387 सम्यायां कन्
संज्ञायां कन् 87 ह्रस्वः ह्रस्व ह्रस्व हेतु का या संज्ञा तस्यां गम्यमानायां कम् हम्म? ह्रस्वे हेतुः भवेत् सा संज्ञा पूर्वस्यापवादः वंशकः अस्तु पूर्वं किमस्ति ह्रस्वे हम्म, तर्हि काशिकाकारः ह्रस्वे हेतु कन् प्रत्ययो पूर्ववंशकः अस्तु कदाचित् ह्रस्वत्व प्रसंगः अत्र यदि नास्ति कुत्र पारिजातकः इत्यत्र तर्हि योगविभागः शरणं भवति तथा वा कन् अत्र द्रष्टव्यः पारिजातकः इति सिद्ध्यति सन्तानः इति अस्ति तद्विषये किं कथयति द्वौ वृक्षौ ज्ञातौ मन्दारः पारिजातकः सन्तानः सम्यक् तनोति अत्र टङ्कणदोषः जातः अस्ति पुष्पाति इति नास्ति पुष्णाति इति अस्ति सम्यक् तनोति अर्थात् पुष्णाति पोषणं करोति इत्यर्थः इत्यर्थे सम् इति उपसर्गे तन् धातु तनु विस्तारे इति भवति तस्य तन् अवशिष्यते उदित् अस्ति सः धातुः ज्वलितिकसन्तेभ्यो णः अनेन सूत्रेण णप्रत्ययो भवति सम् तन् ण ण एतस्य अवशिष्यते ण प्रत्ययः यः अस्ति सः णित् अतः अत उपधायाः इत्यनेन तन्न इत्यत्र यः उपधावर्णः अकारः तकारोत्तरवर्ती अ अकारः तस्य दीर्घः भवति सन्तान सन्तान मकारस्य अनुस्वारादिकं कृत्वा सन्तान विभक्तिकार्ये कृते सन्तानः इति प्रयोगः सिद्धः भवति सम्यक् तन्यन्ते पुष्पाणि अस्मिन् इति अधिकरणे हलश्च इति घञि वा एवम् एवमपि व्युत्पत्तौ हरश्च इत्यनेन अधिकरणार्थे घञ् प्रत्ययं कृत्वापि सन्तानशब्दः साधयितुं शक्यते घञ् अपि उपधावृद्ध्यर्थं निमित्तम् अस्ति कः सः ञकारः अनुबन्धः समीचीनम् कल्पवृक्षश्च इत्यस्ति कल्पवृक्षविषये किं कथयति कल्पः अर्थात् संकल्पितः अर्थः हाँ? कल्पः संकल्पितः अर्थः तस्य वृक्षः कल्पस्य एषः वृक्षः भवति जन्यजनकभावसम्बन्धे अत्र षष्ठी अस्ति इति कथयति यथा राज्ञः पुरुषः जन्यजनकभाव न न तत्र तु स्वस्वामित्वभावः अस्ति हा सुवर्णस्य कुण्डलं तत्र तु प्रकृतिविकृतिभावः हा। रामस्य पुत्रः तत्र जन्यजनकभावसम्बन्धः अस्ति जन्यः पुत्रः जनकः रामः तर्हि कल्पस्य वृक्षः तर्हि जन्यः वृक्षः जनकः कल्पः अत्रापि पौराणिकमैतिह्यं किमपि स्यात् सङ्कल्पितार्थः कश्चन कृतः सङ्कल्पः कश्चन कृतः तस्मात् सङ्कल्पात् सः वृक्षः जातः अतः अत्र इतिहासः द्रष्टव्यः पुराणेषु एवं कल्पवृक्षः कल्पशब्दस्य व्याख्यानं तु कल्पपर्यायेषु अग्रे स्यात् अपि च तत्र कृपधातोः वस्तुतः घञ् प्रत्ययान्तः कृपोरोलः इत्यादिकं कृत्वा कल्पशब्दः साध्यते अग्रे आगमिष्यति तत्र साधयिष्यामः वृक्षशब्दस्तावत् वृश्च छेदने ओवृश्चुछेदने इत्यतः औणादिके सप्रत्यये कृते सिद्ध्यति सोऽपि वृक्षपर्यायेषु अग्रे चर्चिष्यते अत्र तु प्राधान्येन समासविचारः
सम्यक्। अतः एवमत्र समासः द्रष्टव्यः, व्युत्पत्तिश्च ज्ञातः। पुंसि वा हरिचन्दनम् इति नाम हरिचन्दनशब्दः पुंसि विकल्पेन भवति, तर्हि कः अर्थः आगतः? पुंसि अपि भवति, क्लीबे अपि भवति इति खलु। अतः तत्र उच्यते आदौ चन्दनशब्दस्य व्युत्पत्तिः उच्यते। चन्दयति, चदि आह्लादने नाम आह्लादं प्रसन्नताम् उत्पादयति, ण्यन्तः एषः धातुः। अतः नन्दिग्रहि पचादिभिः ल्युणिन्य च इत्यनेन ल्युप् प्रत्ययः भवति, यु अवशिष्यते, तस्य स्थाने योरनाको इत्यनेन अनादेशः। चन्दनशब्दः साधितः खलु। हरेश्चन्दनः, ततः एवं रीत्या षष्ठी समासः क्रियते। हरिः यः वर्तते तस्य चन्दनः, हरि हरिचन्दनः, तादृशः वृक्षः यस्य यः सः हरेः एव वर्तते, हरेः एव आह्लादकरः सः अस्ति, अतः देववृक्षः सोऽपि भवति। हरिचन्दनमस्त्री तदेव अत्र पङ्क्त्यन्तरमपि दृश्यते। स्त्रीलिङ्गस्य निषेधः कृतः, तर्हि पुल्लिङ्गे नपुंसकलिङ्गे च हरिचन्दनशब्दः भवति। हरिचन्दनः इत्यपि वक्तुं शक्यते, हरिचन्दनम् इत्यपि अत्र मूले उक्तमेव अस्ति, साक्षात् तस्य लिङ्गव्यवस्थापि सूचिता एव, पुंसि वा इति खलु। हरिचन्दनमस्त्री स्यात् त्रिदशानां महीरुहे, त्रिदशानां नाम देवानां, महीरुहे नाम वृक्षे, नपुंसकं तु शीर्षे, नपुंसकं तु गोशीर्षे, गोः शीर्षभागार्थे अपि नपुंसकलिङ्गे हरिचन्दनशब्दः व्यवह्रियते। ज्योत्सना कुङ्कुमयोरपि, नपुंसकलिङ्गे ज्योत्सनार्थे नाम चन्द्रिकार्थे, कुङ्कुमार्थे अपि एष शब्दः अस्ति इति प्रक्षिप्तश्लोकः कश्चन अत्र दृश्यते। एवमपि अस्ति। एवं पञ्च इमानि नामानि हरिचन्दन नाम देवतरुणां सन्ति। एषः श्लोकः सम्पन्नः। भवतां कश्चन प्रश्नः तर्हि वदन्तु महोदय। महोदय, अत्र प्रत्येकं पदे अन्ते आम्। सुद्रुमे इति वदति। यथा महोदय मन्दार स्यात् सुद्रुमे, कुत्र पारिभद्रे कुत्र? अकर्पणे। अच्छा, अत्र अत्र हा हा। मन्दारः स्यात् सुरद्रुमे, नाम मन्दारशब्दः सुराणां द्रुमार्थे अस्ति, द्रुमः नाम वृक्षः। पारिभद्रेऽर्कपर्णे च, पारिभद्रार्थे अपि अस्ति, अर्कपर्णार्थे अपि अस्ति। इदानीं पारिभद्रः कः तद् द्रष्टव्यम्, अर्कपर्णः कः तदपि द्रष्टव्यम्। मन्दारो हस्तिधूर्तयोः, मन्दारशब्दः हस्तिनः अर्थे अपि भवति, धूर्तस्य अर्थे अपि भवति इति भावः। अस्तु, अग्रे अपि अस्ति महोदय। यथा महोदय सन्तान् इति अस्ति, तत्रपि सन्ततो गोत्रे स्यात्। सन्तान कुत्र गतम्? सम्यक् तनोति पुष्णादि। हा, सन्तानः सन्ततौ गोत्रे स्यात्, संततिः अपत्यम, किड्स, बच्चों के अर्थ में भी होता है। गोत्रार्थे अपि भवति संतान शब्दः। स्यादपत्ये सुरद्रुमे, अपत्यार्थे अपि भवति, सुरद्रुमे नाम सुराणां द्रुमार्थे अपि भवति। एषः अपि प्रक्षिप्तश्लोकः। सन्ततिः अपत्यम्, अनयोः कश्चन अर्थभेदः अपि भवितुमर्हति। यद्यपि अपत्यार्थे सन्तति शब्दः अपि प्रयुज्यते, परन्तु सम्यक् विस्तारः अपि सन्ततिः इति भवितुम् अर्हति, अर्थान्तरमपि भवितुमर्हति। अतः अस्मिन् श्लोके वारद्वयं द्विरुक्तिः अस्ति इति न शङ्कनीयं। सन्ततिः अपत्ये, अपत्यं च, एवं रीत्या एवमस्ति पुनः मान्यः। पुनः पुनः मन्दार इति महोदय, तत्र अन्ते दत्ता सरलत्वात् वा, तस्य को अर्थः महोदय? कुत्र कुत्र? मन्दार इति यत्र उपरि खलु। हा मन्दाधारा अस्य सरलत्वात् इति वा। हा, नाम तस्य कापि धारा अस्ति, सरला अस्ति, कठिना नास्ति।
सा धारा कस्य तत्तु द्रष्टव्यम्। तस्मिन् पर्वते कापि नदी अस्ति वा, ततः जलं प्रवहति वा, अथवा तस्मात् पर्वतात् तत्र प्रपातरूपेण, झरना बोलते हैं ना, इंग्लिश में क्या बोलते हैं झरने को? वाटरफॉल। हाँ हाँ, वाटरफॉल। तस्मात् प्रपात रूपेण, वाटरफॉल रूपेण किमपि नाम तथा जलं पतति, यत् सरलम् अस्ति, कठिनं नास्ति, कठोरं नास्ति, विनाशं न करोति। अतः तस्य धारा सरला अस्ति, परन्तु तत्र धारा का जलस्य एव, वस्तुधारा जलस्य एव भवति। लक्षणया धारा शब्दः भिन्नार्थेपि प्रयुज्यते, यथा भक्तेः धारा अस्ति। तर्हि तत्र भक्तिः नाम तत्र भक्तिः तु न खलु जलं, तथापि सः उपमा किमपि तत्र क्रियते। अतः अत्र का धारा, तदर्थं तु पुराणप्रसङ्गः द्रष्टव्यः अथवा इतिहासः द्रष्टव्यः। इतिहासश्च मया सर्वः नाधीतः, अतः यदि अत एव भवन्तः मध्ये मध्ये साहाय्यं कुर्वन्ति खलु, ये जानन्ति ते सूचयन्ति अपि, अन्यथा यदा कदाचित् पठिष्यामः तदा स्मरणं भवति, अमरकोशे एवं पठितमासीत्, मन्दारस्य धाराविषये चर्चा कृता आसीत् खलु, आम् तदेव एतत्। यदि इतिहासपठनसमये इतिहासश्च पुराणैः रामायणमहाभारताभ्यां ब्राह्मणारण्यकादिभिः ग्रन्थैश्च ज्ञायते। एवमस्ति। वेदे इतिहासः नास्ति इति एकः पक्षः, अस्ति इति अपरः पक्षः। अस्तु, सः विषयः विवादस्य अत्र चर्चा न गच्छामः। मन्दारः इति द्रुमः वा? आमां, पञ्चद्रुमाः खलु एते, पञ्चवृक्षाः, पञ्चैते देवतरवः, द्रुमः नाम वृक्षः खलु, तरुः खलु। नदी अपि अस्ति खलु, मन्दार नदी। एवं वा? हा, परन्तु नदी यदि अस्ति तर्हि नदीनामसु कदाचित् अग्रे पठ्येत। अत्र तु देवतरुपर्यायेषु मन्दारशब्दः पठितः अस्ति। तथा अस्ति चेत् किञ्चित् पश्यामः। भवती तत्र एकवारम् एतदस्ति खलु, कुत्र कोशान्वेषणं कुत्र गतवान्? अत्र पश्य, यत् मन्दार मन्दारपुष्प बहुपुष्प सुपूजिताय इति आगच्छति खलु, तत्र पञ्चाक्षरस्तोत्र देववृक्षनिम्ब, हा अस्ति खलु, निम्बतरुः, न निम्बतरुः एव अस्ति मन्दार, ओह, निम्बतरोः कृते अपि मन्दार इति नाम अस्ति भोः, पश्यन्तु। हम्म, अर्कः मन्दारः मन्दिर अस्तु, कल्पद्रुमे एवमेव उक्तं, पञ्च इति मन्त्रप्रजातस्मात् इति अमरकोशे। नद्यर्थे स्यात्, यदि स्यात् तर्हि अग्रे पश्यामः, आगच्छेत् कुत्रचित्। महोदय, सन्ततिः इति पुत्रस्य पुत्र्याः उभयोः विषये भवति। गोत्रम् इति केवलं पुत्रस्य एव भवति खलु? सन्ततिः कस्मिन् पुनः उच्यताम्? सन्ततौ सन्तानः सन्ततौ गोत्रे आ, स्यात्, अपत्ये सुरुद्रमे। न न, भेदः, अनयोः भेद, सन्ततिः गोत्रम्, अत्र भेदः का? भेदः कः इति वा? हा हा, हम्म, तदेव। गोत्रं तु नाम वस्तुतः गोत्रम् अपि अपत्यवाचकं पाणिनीये क्वचित् व्यवह्रियते। यथा अपत्यं पौत्र प्रभृतिगोत्रम् इति सूत्रं भवद्भिः श्रुतं स्यात्। अतः परन्तु कुलस्य काचित् विशिष्टा परम्परा भवति। अ, यथा वयं कौण्डिन्यगोत्रीयाः, वसिष्ठगोत्रीयाः, भरद्वाजगोत्रीयाः, किमपि किमपि अस्माकं वंशस्य मुख्यः ऋषिः सः भवति। अतः अस्माकं कुलं तद् ऋषिणां न ज्ञायते। अस्माकं कुलं वसिष्ठकुलम्, अतः अस्माकं गोत्रं वासिष्ठं, यतः वयं तस्यैव अपत्यभूताः। अतः अत्र किञ्चित् अर्थभेदः, यद्यपि अन्ततः तत्रापि अपत्यार्थः एव गम्यते, परन्तु विशेषेण गोत्राचारादिषु कर्मकाण्डपद्धतिषु, विवाहादिषु अथवा
षोडशसंस्कारादिषु गोत्रपरम्परा काचित् वर्तते। तत्र गोत्रशब्दः स- केवलं सन्तत्यर्थः एव न, परन्तु तस्य कुलस्य विशेषपरिचयवाचकः इति अपि अवगन्तव्यम्। किञ्च सन्तति इति शब्दः अपि गोत्रार्थे अपि अस्ति, तत्र अपत्यार्थे अपि अस्ति, परन्तु एकः तस्य अन्योपि अर्थः दृश्यते। एकः किं, बहवः अर्थाः दृश्यन्ते। यथा पङ्क्तिः इत्यपि अर्थः अस्ति, विस्तारः इत्यपि अर्थः अस्ति। पुत्रः, अपत्यानि तु भवन्ति एव, अथ एवमत्र ज्ञातव्यम्। गो तर्हि अत्र यदि विस्तारः अपि च पङ्क्तिः इति अर्थः स्वीकृतः, गोत्र इत्यत्र वंशस्य गोत्रं यद्भवति सः अर्थः स्वीकृतः। अपत्यम् इत्यत्र नाम सन्तानः, अर्थात् तदेव यद्वयं वदामः, अ, यथा रामः दशरथस्य अपत्यम् इति अर्थे यदि अपत्यः स्वीकृतः, तर्हि एवमत्र अर्थभेदः अस्माभिः, अर्थभेदेन एषः श्लोकः अस्माभिः सङ्गमनीयः। अन्यथा सन्ततिशब्दः, गोत्रशब्दः, अपत्यशब्दः, एतत् शब्दत्रयमपि अत्र समानार्थे एव स्वीकृतं, तर्हि तु द्विरुक्तिदोषः भवति खलु। द्विरुक्तिः किं, त्रिरुक्तिदोषः भविष्यति। तथा व्यर्थं कार्यं तु न कुर्यात् खलु श्लोकस्य रचयिता इति स्वप्रज्ञया अस्माभिः अत्र सिद्धान्तनिर्णयः करणीयः इति चिन्तयामि। अ, हम्म, अ, शङ्करी महोदय, स्पष्टं? हम्म, आम्। मनोज जी। मनोज महोदय किमपि वक्तुकामः? हस्तम् आम् उदरैः। आचार्य। आम्। हा, देवतरुः नाम किं? देवलोके एते तरवः सन्ति इति वा? देवैः एते तरवः प्रीताः इति वा? हा, पौराणिककल्पनाम् अथवा पुराणानाम् अनुसारं पश्यामः यदि, तर्हि तु एकः देवलोकः भिन्नः अस्ति खलु, यत्र यत्र तत्र मुख्यासने इन्द्रः उपविशति, ततः सर्वं शासनं करोति। अतः तस्य लोकस्य ते तरवः वृक्षाः इति। आम्। नाम स्वर्गः, देवानां वासः कुत्र? स्वर्गः। स्वर्गलोकः पृथक् नास्ति। स्वर्गः, नरकम् इत्यादिकं सर्वम् अत्रैव अस्ति। जीवने सन्तोषश्चेत् स्वर्गः अत्रैव, दुःखं चेत् नरकमपि अत्रैव। तर्हि अत्रापि यथा मन्दारवृक्षः तु अधुनापि प्रसिद्धः अस्ति खलु। अ, अथ एतेषु पारिजातवृक्षः अयमपि प्रसिद्धः अस्ति खलु, भवति पृथिव्या भूमौ अपि अस्ति। तर्हि अत्र दृष्टिभेदः अस्ति। यदि तु अवधारणा एषा अस्ति, न देवानां लोकः पृथगेव अस्ति, तत्रैव एते भवन्ति तथा, तर्हि तद् भवतु। यदि अवधारणा एषा अस्ति, न, यत्र आत्मसन्तोषः तत्रैव स्वर्गः, स च कुत्रापि भवितुमर्हति, मङ्गलग्रहे वा, पृथिव्यां वा, कुत्रापि अन्यत्र वा। अतः तादृश नाम आत्मतोषवते तु सर्वत्रापि स्वर्गः एव खलु। अतः अत्रापि एते मन्दारादयः सन्ति, तर्हि देवलोकः एषः अपि भवितुमर्हति। अवधारणायाम् अस्ति, कथं वयम् अवधारणां स्थापयामः, अर्थः तु उभयतः अपि अस्ति। मदीयं तु नैजं मतम् इदमेव, पृथक्तया स्वर्गलोकः कोऽपि नास्ति। सुखानुभूतिः यत्र, आनन्दानुभूतिः यत्र, सः स्वर्गः। कष्टानुभूतिः यत्र, तदेव नरकम्। तत् कुत्रापि वा भवतु। अपि च वेदे इन्द्रादयः शब्दाः सर्वेपि तस्य ईश्वरस्य एव पर्यायशब्दाः इति मम सिद्धान्तः। अत्रापि मतभेदाः सन्ति। वेदे अनेकेश्वरवादः नास्ति। ईश्वरः बहवः न भवन्ति, ईश्वरः एकः एव भवति। यो सावादित्य पुरुषः सो सावहम् ओं खं ब्रह्म इति उच्यते। अतः एवं कथञ्चिदपि समन्वयनं तु कथञ्चिदपि शक्यते महोदय।
अस्तु आचार्य। हाँ, हाँ, अनुराधा जी वदन्तु। नमस्कार आचार्य। नमो नमः। मम कृते किं पुस्तकमिदं दर्शयितुं शक्यते वा? आम् आम्, एतदेव खलु यत् पुरतः अस्ति। पुरतः अस्ति, किन्तु मुख्य पृष्ठं दर्शयति वा? एतदेव अस्ति मान्यः मुख्यम्। कवर् पेज् इति अच्छा, भवति। कवर् पेज् अस्तु। एतद् तत्र ग्रुप् मध्ये अपि अस्ति। आम्, नाम सम्यक् टेलिग्राम् बहु मध्ये तत्र भवन्तः अन्वेषणं कुर्वन्तः गच्छन्ति, तत्रापि अस्ति। अन्यथा पुनः अपि प्रेषयिष्यामि, एकवारं मां स्मारयन्तु। एतत् पुस्तकम् अतीव श्री प्रसिद्धं भवति। महामहोपाध्याय श्री भट्टोजी दीक्षितस्य पुत्रः अस्ति, आत्मजः अस्ति। कः? भानुजी दीक्षित महोदयः। एतेन सुधा इत्याख्या काचित् व्याख्या रचिता अस्ति। एषा व्याख्या रामाश्रमी व्याख्या द्वारापि ज्ञायते। अस्याः व्याख्यायाः नामान्तरं रामाश्रमी व्याख्या इत्यपि अस्ति। अतः एतद् आन्लैन् नाम आर्कैव् मध्ये कुत्रचित् भवन्तः सर्च् कुर्वन्ति, सुखेन लप्स्यते। सुधा व्याख्या आफ् अमरकोश टकाटक् कुर्वन्ति चेत् गूगल् मध्ये आगच्छति। अन्यथा अहं लिङ्क् एकं प्रेषयिष्यामि, ततः भवन्तः सुलभतया प्राप्तुं शक्ष्यन्ति। अमरकोशस्य बह्व्यः व्याख्याः सन्ति। तासु व्याख्यासु एषा व्याख्या वैयाकरणानां दृष्टौ आम्, अस्माकम् अतीव उपयोगिनी भवति। वस्तुतः सर्वेषामपि, वैयाकरणानामेव न, सर्वेषामपि दृष्टौ अतीव उपयोगिनी भवति। तत्समकालिकानां केषाञ्चन खण्डनमपि अस्यां व्याख्यायां वर्तते। नाम तत्र एतद् एकः तत् समकालिकः मुकुटः कश्चन जातः, तस्य पदे पदे खण्डनं करोति एषः। यत्तु मुकुटवाः तन्न इत्यादिकं तद्भवतु नाम, परन्तु एवं रीत्या एषा भवति मान्यः व्याख्या। सम्यक्। आम्। धन्यवादः। अस्तु, नमो नमः। आम्, महोदय तर्हि हाँ जी। महोदय पारिजात इति तु घञ् प्रत्ययं स्वीकृत्य अपि सिद्धं महोदय। तत्र अधिकरण इति अर्थः कथं लभ्यते? विवक्षानुसारम्। अत्र पश्यन्तु, अमरसिंहो हि पापीयान् सर्वं भाष्यमचूचुरत्। नाम महाभाष्यस्य चौर्यमेव तेन कृतम् अस्ति। स्वकीयं तु श्लोकरचना एव अस्ति। नाम अमरकोशे यद्वयं पठामः तद् व्याकरणस्य महाभाष्ये एव अस्ति, ततः एव स्वीकृतमस्ति। भवतु नाम। हाँ, भवान् वदति अधिकरणत्वं विवक्षानुसारं भवति महोदय। विवक्षा च नाम कथम् इति चेत् तत्र एतद् भवति खलु। हाँ, किं किं तत्र उक्तं? पारिजातः कथमासीत् तद्? व्युत्पत्तिं स्मरति वा? वदतु एकवारम्। अत्रैव दत्ता महोदय, एकनिमिषम्। हम्म। पुनः पृष्ठात् भ्रष्टः। तर्हि किमपि नाम तादृशानि पुष्पाणि फलानि सन्ति तस्मिन्, अतः कारणात् सः पारिजातः अस्ति इति आगच्छदस्ति। अत्र पश्यतु, अत्र पश्यतु। अत्र सम्यक् तन्यन्ते पुष्पाणि अस्मिन्। सम्यक बहुत अच्छे प्रकार से तन्यन्ते विस्तार को प्राप्त होते हैं, विकास को प्राप्त होते हैं पुष्प फूल जिसमें, ऐसा यह वृक्ष पारिजातकः अस्ति। अतः पारिजात वृक्षः अधिकरणम् अस्ति, आधारः अस्ति। केषां? पुष्पाणां। यत्र तानि पुष्पाणि सम्यक्तया तन्यन्ते। न न, पारिजातविषये नास्ति, सन्तानविषये अस्ति एषः विचारः। यतः सम्यक् अर्थे सम् अस्ति, तनधातोः हल् घञ् प्रत्ययकृत सन्तानशब्दः सिद्धः भवति। सम्यक्। अस्तु, किन्तु महोदय अत्र पारिजातजन्यत्वेन अस्य अस्ति, अत्र अस्य अस्ति इत्यर्थे अपि महोदय अर्षाद्य
इति सूत्रेण अच् प्रत्ययं कृत्वा कुत्र स्थापितं। अस्ति तत्तु मया न पाठितं भगिनि। पारिजातः तस्य किञ्चिदुपरि महोदय, अत्रैव किञ्चिदुपरि। तत्तु भवान् अत्रैव पूर्वं महोदय। पृष्टवान् सन्तानविषये, अधुना भवान् पारिजातविषये पृच्छन् अस्ति वा? आम् आम् कुत्र महोदय, आम् कुत्र? आम्। तृतीयपङ्क्ति महोदय, यत्तु पारिजातजन्यत्वेन अतः सः अस्य अस्ति। खण्डनविषयः त्यज्यताम्। यत्तु अर्थात् जो तो पारिजातः जन्यत्वेन अस्य अस्ति, पारिजात जन्यत्व के रूप से इसमें है, ऐसा कहा। अर्षाद्यच पारिजात समुद्र तत्र भवितुर् इति, हाँ, ऐसा ऐसा मुकुट ने कहा है, वह नहीं है। वृद्धाचर्य अपवाद से प्रसंगात, उसमें कारण भी बता रहे। एतत् खण्डनमस्ति। अस्तु अस्तु महोदय, धन्यवादः। एतत् खण्डनं यदि भवान् इतोपि विस्तरेण सरलतया सूक्ष्मतया इतोपि एतेषां अत्र समयं प्रदाय बुद्धिं प्रदाय इतोपि ज्ञातुम् इच्छति, तर्हि मम कौमुदी कक्षां प्रविशतु। यतः कौमुदीं यदा भवान् क्रमेण पङ्क्तिशः सिद्धान्तशः पठिष्यति, तर्हि एतेषां खण्डनमण्डनादिकं स्वयमेव भवान् निर्णयम् अर्थनिर्णयं च कर्तुं समर्थः भविष्यति। अन्यान् अपि वदामि। मम काश्चन कक्षाः प्रचलन्ति सिद्धान्तकौमुद्याः आरम्भात् मुनित्रयमित्यतः आरभ्य सर्वं रिकार्डिङ्ग्स् अपि उपलब्धम् अस्ति। पाठः अधुना प्रचलति अजन्तपुल्लिङ्गप्रकरणे सम्यक्। कृदन्तकक्षा एका चलति, सा तत्रापि पङ्क्तिशः समन्वयनं क्रियते। कृदन्तकक्षा अमरकोशशब्दानां ज्ञानाय सापि उपयोगिनी अस्ति, प्रथमकक्षापि उपयोगिनी अस्ति। एवम् ईषद् प्रौढविषयस्यापि कक्षा चलति। वैयाकरणभूषणसारः तत्रापि एका कक्षा चलति। किञ्च सम्भाषणविषये अपि, सम्भाषणकौशलवर्धनाय अपि एका कक्षा प्रचलति। सा कक्षा अस्ति एतत् दीक्षापाठ्यक्रमस्य द्वितीयं पुस्तकं, द्वितीया दीक्षा अद्यत्वे प्रवर्तमाना अस्ति। अतः न एवमपि सम्यक् अस्ति, भवन्तः व्युत्पत्तिम् एवम् अत्र शृण्वन्तः सन्ति, तस्य कश्चन संस्कारः भवति। परन्तु खण्डनमण्डनादिविषयः अन्तः यः अस्ति तस्य ज्ञानाय भवन्तः तत्र कौमुदी कक्षाम् आयान्तु। न्यूने समये अधिकं पाण्डित्यम् अर्जितं कौमुद्याः अध्ययनेन भवति। कृदन्तकक्षा कदा भवति इति महोदयः पृच्छति। कृदन्तकक्षा प्रतिबुधवासरं प्रातः 7 भवति मान्यः। अपि च सिद्धान्तकौमुदी-कक्षा तु सप्ताहे वारद्वयम् अस्ति। एवमस्ति। सम्यक्। अन्यत् महोदय? महोदय, कदा भवति महोदय कौमुदी कक्षा कदा भवति? कौमुदी-कक्षा एकक्षणं मङ्गलाचरणं करोमि, ततः पूर्वं वद, आम्। परं वद। ॐ यस्य ज्ञानदया सिन्धोरगाधस्यानघा गुणाः सेव्यतामक्षयो धीराः स श्रिये चामृताय च। एवञ्च अमरकोशः इत्याख्यस्य ग्रन्थस्य एषः 49 पाठः अस्माकं क्रमे सम्पन्नतां गतः। 50 श्लोकः। अग्रिमपाठे पुनः अग्रिमविषयमादाय उपस्थिताः भविष्यामः।